गणानां त्वा गणपतिगुं हवामहे कविं कवीनामुपमश्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पदान् शृण्वन्नोतिभिस्सेदसादनं श्रीमहागणाधिपतये नमः श्रीमहासरस्वत्यै नमः श्रीगुरुभ्यो नमः हरिः ॐ श्रीगणेशाय नमः अग्निर्नः पादुकृत्तिकाः नक्षत्रं देवमिन्द्रियम् इदमासां विचक्षणम् अविरासं जुहोदन यस्य भान्तिरश्मजो यस्य केतवः यस्येमा विश्वा भुवनानि सर्वा सकृत्यकाभिरभिसंवसानः अग्निर्नो देवस्य विदे दधातु आयातु देवस्य विदोपयातु हिरण्ययेन सुव्रता रथेन अहनहस्तकुंशभगो विद्मनापसं प्रयच्छन्तं बपरिमुण्यमच्छ हस्तप्रयच्छत्वमृतं वसीयः दक्षिणेन प्रतिगृह्णीम येन तु दातारमध्यस्य विदा विजय यो नो हस्ताय प्रसवादियज्ञम् ॐ जातवेदसे सुनवाम सोममराति यतो निदहादिवेदः सनः पर्षदति दुर्गाणि विश्वानावेव सिन्धं दुरितात्किग्निः तामग्निवर्णां तपसा ज्वलन्तीं वैरोचनीं कर्मफले सुजुष्टां दुर्गां देवीं शरणमहं प्रपद्ये सुतरसे तरसे नमः अग्ने त्वं वारयानव्यो अस्मान् स्वस्तिभिरति दुर्गाणि विश्वा पोष्य पृथ्वी बहुलान उर्वे भवातोकायतनजायशीयोः विश्वानि नो दुर्गः जातवेदस्सिन्धं ननावादुरितादिवर्षि अग्ने अत्रिवन्मनसा गृणानो अस्माकं भवत्यभिदातनो न प्रदनाजतगो सह मानवग्रमग्निगो वेम परमात्सतस्थातु सनः पर्षदति दुर्गाणि विश्वाक्षामद्देवोति दुरितात्किग्निः प्रत्नोषिकमेत्योद्धरेषु सनाच्यहोदानव्यश्चतस्थि स्वाञ्चाग्नेतरमं विप्रयस्वास्मभ्यं च सौभगमायजस्व गोभिर्जुष्टमयजो निषिक्तं दवेन्द्रविष्णोरणसञ्चरेम नागस्य पृष्ठमपि संवसानो वैष्णवीन् लोकैमादीन्तां कात्यायनाय विद्महे कन्याकुमारी धीमहि तन्नो दुर्गिः प्रचोदयातु हरिः ॐ तत्सत्।